श्रीपराशर उवाच शृणु मैत्रेय विप्रर्षे स्तोत्रम् श्रीहनुमत्परम् कृतम् सर्ववानरैश्च श्रीवानरगीताभिधम् स्तोत्रम् सर्वोत्तमम् चैव हनुमत्तत्त्वदर्शनम् सर्वमायाहरम् चैव आधिव्याधिविनाशनम् अगस्त्येन पुरा प्रोक्तम् सर्वेषाम् मुनिसन्निधौ इन्द्रेण याचितेनैव लोकोपकरणेच्छया इन्द्रोऽथ परिपप्रच्छ सत्कृतम् मुनिपुङ्गव अगस्त्यम् च महात्मानम् आसीनम् च सुखासने देवदेव भवाम्भोधेः दुस्तरात् कलुषेन्द्रियाः जनाः कथम् तरन्तीह तन्मे वद कृपानिधे। श्री अगस्त्य उवाच हनुमतः कृतम् स्तोत्रम् वानरैर्विमलात्मभिः पठन्ति ये सदा मर्त्याः तच्चित्ता विमलात्मकाः तरन्ति भवपारोधिम् प्राप्नुवन्ति हरेः पदम् आयुः कीर्तिर्यशश्चैव लभन्ते नात्र संशयः। ॐ अस्य श्रीवानरगीतास्तोत्रमन्त्रस्य अगस्त्यो भगवान् ऋषिः जगतीच्छन्दः श्रीहनुमान् देवता मारुतात्मज इति बीजम् अञ्जनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् श्रीहनुमत्प्रसादसिद्ध्यर्थे पारायणे विनियोगः ध्यानम् वामे जानुनि वामजानुमपरे ज्ञानाख्यमुद्रान्वितम् हृद्देशे कलयन्मुतो मुनिगणैरध्यात्मदक्षे क्षणः आसीनः कदलीवने मणिमये बालार्ककोटिप्रभः ध्यायन् ब्रह्म परम् करोतु मनसा शुद्धिम् हनुमान् मम सञ्जीवपर्वतोद्धार मनो दुःखम् निवारय प्रसीद सुमहाबाहो त्रायस्व हरिसत्तम। सुवर्णशैलस्य गवाञ्च कोटिशतस्य यच्च दानस्य नैवास्ति समम् फलम् च ध्रुवम् च तन्मारुतिदर्शनेन हनुमन्निति मे स्नानम् हनुमन्निति मे जपः हनुमन्निति मे ध्यानम् हनुमत्कीर्तनम् सदा रामभक्तचरिता कथामृतम् वायुतनय गुणानुकीर्तनम् रामदास तव पादसेवनम् सम्भवन्तु मम जन्म जन्मनि माता सुवर्चला देवी पिता मे वायुनन्दनः बान्धवा हनुमद्भक्ताश्च स्वदेशो भुवनत्रयम् भक्तकल्पतरुम् सौम्यम् लोकोत्तरगुणाकरम् सुवर्चलापतिम् वन्दे मारुतिम् वरदम् सदा
वायुपुत्रेण महता यद्यदुक्तं करोमि तत् न जानामि ततो धर्मं मद्धर्मं रक्ष मां सदा। समीरसूते सततं त्वदाज्ञया त्वदंशः प्रेरितमानसेन्द्रियः करोम्यहं यच्च शुभाशुभं प्रभो त्वत्प्रीतये मत्कृतमस्तु तत्सदा। रामादीनां रणे ख्यातिं दातुं यो रावणादिकान् नावधीत् स्वयमेवैकः तं वन्दे हनुमत्प्रभुम्। भौमस्य वासरे पूजा कर्तव्या हनुमत्प्रभोः भवेत्स सुचिरायुश्री पुत्रमित्रकलत्रवान्। आमिषीकृतमार्ताण्डम् गोष्पदीकृतसागरम् तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। नमाम्यहं वायुजपादपङ्कजम् करोमि तद्वायुजपूजनं सदा। वदामि वातात्मजनाम मङ्गलम् स्मरामि वायोर्भवकीर्तनं शुभम्। सप्तषष्टिर्हतान् कोटि वानराणां तरस्विनां यः सञ्जीवनयामास तं वन्दे मारुतात्मजम्। तनौ बालपाशः पिता पार्वतीशः स्फुरद्बाहुदण्डौ मुखे वज्रदंष्ट्रा सती चाञ्जना यस्य माता ततोऽन्यम् न जाने न जाने न जाने न जाने। बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। सीताशोकस्य नाशाय श्रीरामे शोकनाशनम् साधकानां सुखं धन्यं वायुसूनुं नमाम्यहम्। अञ्जनावरपुत्राय रामेष्टाय हनुमते सर्वलोकैकवीराय भविष्यद्ब्रह्मणे नमः। हनुमत्सदृशं दैवं नास्ति नास्तीति भूतले तं पूजयन्ति सततं ब्रह्मगौरी महेश्वराः। आलोड्य वेदशास्त्राणि न दैवं हनुमत्परम् इदमेकं सुनिर्णीतं न दैवं हनुमत्परम्। मङ्गलं हनुमन्नित्यं मङ्गलं कपिपुङ्गवा मङ्गलं चाञ्जनासूनो मङ्गलं राघवप्रिया। करुणारसपूर्णाय जगदानन्दहेतवे कुक्षिस्थाखिललोकाय
हनुमद्ब्रह्मणे नमः। दाता दापयिता चैव लोकानां रक्षकस्तथा प्रेरकश्चानुमोदश्च कर्ता भोक्ता कपीश्वरः। भुक्तिमुक्तिप्रदं नाम विहाय हनुमन्तव संसरन्ति जना मूढाः किं विचित्रमतः परम्। मत्प्रार्थना फलमिदं मम जन्मनश्च नेच्छामि किञ्चिदपरम्। हनुमन्महात्मन् त्वद्दासदासजनपादरजो निकेतम् अस्मद्धितं भवतु सेवकपारिजात। रसने रससारज्ञे मधुरास्वादकाङ्क्षिणि हनुमन्नाम पीयूषम् सर्वदा रसने पिब। कुतो दुर्दिनं वा कुतो भौमवारः कुतो वैधृतिस्तस्य भद्रा कथं वा कुतो वा व्यतीपातदोषक्षुतं वा हनुमत्पदध्यानवीता शुभस्य। त्रातारो भुवि पादाश्च मार्गाश्च रसने त्वया हनुमन्निर्मिताः सन्ति जनानां हीनता कुतः। धन्योऽस्म्यनुगृहीतोऽस्मि पुण्योऽस्मि महीतोऽस्म्यहम् हनुमन् त्वत्पदाम्भोज सेवा विभवयोगतः। त्वत्तोऽन्यः शरणं नास्ति त्वमेव मम रक्षकः। अतो मयि कृपादृष्ट्या हनुमन् रक्ष मां सदा। सदा पापौघनिष्ठ्यूतम् पापेषु हृष्टमानसम् पापात्मानं महापापम् रक्ष मां हनुमत्प्रभो। हनुमदाज्ञया यच्च भावि तद्भवति ध्रुवम् यदभावि न तद्भावि वृथा देहपरिश्रमः। अपराधशतं नित्यं कुर्वाणं मां नृशंसकम् क्षमस्व दासबुद्ध्या त्वं हनुमन् करुणानिधे। हनुमतो न परं परमार्थतः हनुमतो न परं परमार्थतः इति वदामि जनान् परमार्थतः न हि परं भवतात्र विचक्षणः। इतीदं वानरप्रोक्तं सर्वपापहरं वरं सर्वज्ञानप्रदं चैव सर्वसौभाग्यवर्धनम् इति श्रीपराशरसंहितायां पराशरमैत्रेयसंवादे श्रीपञ्चमुख हनुमन्मन्त्रविवरणे श्रीवानरगीता नाम 670तमः पटलः समाप्तः।